503 इच्छन्तु हन्त यदिनः कदिचिद्धनौघम् मुञ्चन्तु भैक्षचरणं कलयन्तु माव हर्यङ्घ्रिपङ्गुरुह किङ्कर तारताश्चेत् अङ्कप्रसक्तिरकलङ्ककृतां कृतेषाम् भवता किमुक्तं धनार्जनं कुर्वन्ति एतयः इति दोषः आरोपितः केचन कुर्वन्ति सर्वे न कुर्वन्ति धनौघं द्रव्यस्य यः सञ्चयनं तावत् ते तावत् इच्छन्तु अथवा मुञ्चन्तु त्यजन्तु भिक्षाचरणं कुर्वन्तु उत न किन्तु ते हर्यङ्घ्रि पङ्गेरुर किङ्करदाराः हरे के विष्णोः चरणौ एव पङ्केरुहं तामरसं कमलं तत्र विद्यमानाः वर्तन्ते अतः तयोः किङ्करतां तादृश परमात्मनः चरणारविन्द किङ्करतां ये कुर्वन्ति अङ्गप्रसक्तिरकलङ्ककृतां तेषाम् अतः तेषां हरिभक्तिप्रभावादेव तेषाम् एतादृशदोषाः न सम्भवन्ति इति तात्पर्यम् अवगतं वा अत्र भगवता गीतायामपि उक्तमस्ति अपि चेत् सुदुराचारः भजते माम् अनन्यभाक् साधुरेव सम्यक् मन्तव्यः सम्यक् व्यवहितो इदः इति भगवद्गीतायां कृष्णोक्तम् नाम यः भगवन्तं निश्चलभक्त्या स्तोत्रं करोति तस्य धनार्जनादिरूप दोषाः अपि नश्यन्ति इति तात्पर्यम् अवगतं वा अवगतं स्वामी इतोपि यत्पुनः अभिहितं पणिवर्य पर्यङ्कैर्याथात्म्यं पर्यटनमपि तुर्याश्रमाननुगुणमिति तदपि निपुण निरूपण विरह विजृम्भितम् नाम पणिवर्यः इत्युक्ते आदिशेषः तस्य पर्यङ्के शयनं करोति विष्णोः तत् कैङ्कर्यं कर्तुं पर्यटनं परिभ्रमादिनं सर्वं कुर्वन्ति तुर्याश्रमस्य अननुगुणं तद् सन्न्यासाश्रममाश्रितः अपि इति उक्तं तत् निपुण निरूपण विरहम् इति भवता सम्यक् निरूपणं न कृतम् इति कुतः केचन पङ्कजलोचनैकैङ्कर्याय पर्यटनायन्ते सन्न्यासिनैः धन्यास्ते स्वतः उपगतस्पृहाविरगाः स्वामी केचन सन्यासिनः पर्यटाडय अट्यन्ते इत्युक्ते पुनः पुनः परिक्रमं कुर्वन्ति अतः ते किमर्थं कुर्वन्ति पङ्कजलोचन कैङ्कर्याय पङ्कजलोचनः नाम तामरे कण्णन् भगवतो विष्णोः कैङ्कर्यस्य एव एतत् कारणाय एव ते कुर्वन्ति स्वतः उपगतः इच्छाविरहः तथा निस्पृगाः वर्तन्ते अतः अस्मिन् लोके ते सुकृतिनः भवन्ति इति नाम सन्यासिनां देशे देशे अटनं तावत् भगवतः कैङ्कर्यार्थमेव अन्यत् स्वयं प्रयोजनं किमपि नास्ति इति तात्पर्यम् इत्थं हि हेय उपादेयविदः उदाहरन्ति हेयं यत् त्याज्यमस्ति तदपि उपादेयमिव वर्तन्ते इति वदति कथं भोगायैव नितम्बिनी परिणयो यागाकृतिः ख्यातये स्वार्थे पाककृतिः कुपात्रविषये यागार्थमर्थार्जनम् स्वाध्यायाध्ययनं प्रतिग्रहकृते पादाय शास्त्राश्रमो पुष्येत् सोदरपूर्तये यदि हरेः कैङ्कर्यमाचर्यते स्वामिन् यदि नितम्बिन्यः नितम्बिनी परिणयः नितम्बिनी इत्युक्ते स्त्री इत्यर्थः स्त्रीणां विवाहः पाणिग्रहणं तावत्
भोगायैव कामवासना पूत्यर्थम तदा दुष्येत् तदा निन्द्यं भवति प्रत्यवायम् उत्पादयति नाम पापं जनयति एवं यदि आचर्यते तदर्थमेव कुर्वन्ति इत्युक्ते अग्निहोत्रादि आश्रमधर्मा एव यागादि ज्योतिष्ठोमादीनाम् अनुष्ठाना एव ख्यातये हे कुर्वन्ति न तु स्वर्गात्यर्थं नाम तत्र विवाहकाले सर्वे वदन्ति धर्मसंरक्षणार्थम् इमां कन्यां परिणेष्ये धर्म नित्यकर्मानुष्ठानத்துக்கோசரம் கல்யாணம் பண்ணிக்கிறேன் அக்னிகோத்ராதி ஆசிரம தர்மங்கள் நடிக்கிறதுக்கோசரம் பண்றேன் तर्हि पाककृतिः नाम स्वभक्षणार्थं न नित्यं तदीयाराधनं कृत्वा स्वयं भोजनार्थं न अपि तु पञ्चमहायज्ञात् अनुष्ठानम् एवं कुपात्रे विषये उत्सितपात्रे तावत् वेश्यादिजन विषये समर्पणार्थं न कर्मार्थमेव स्वाध्यायाध्ययनम् अध्ययनं तावत् स्वाध्याय प्रतिग्रहते परदत्त द्रव्यादि ग्रहणार्थम् एवं प्रतिग्रहते वादाय एवं वादं कर्तुं शास्त्रारम्भः तर्क व्याकरणादि शास्त्रस्य अभ्यासः वादाय न तु तत्त्वज्ञानाय एवं हरेगे कैङ्कर्यं स्व उदरपूर्तये आचर्यते एतत् सर्वं ध्येयं भवति नाम सन्यासिनः न गृहस्थाः अपि एवं दुष्यन्ति दोषयुक्ताः भवन्ति इति अस्य श्लोकस्य अर्थः नाम पुनः वदामि अत्र स्त्रीणां पाणिग्रहणं भोगार्थं यज्ञानुष्ठानां कीर्त्यर्थं पाकक्रिया तावत् स्वस्मै धनसञ्चयः कुपात्रनिमित्तं वेदाध्ययनं दानग्रहणार्थं शास्त्राणां परिश्रमः विवादार्थम् एवं विष्णोः दासत्वं स उदरपूरणार्थं तु निन्द्यं भवति एतत् सर्वं न कर्तव्यम् इति तात्पर्यम् अवगतं वा आं स्वामी एवम् अन्यदपि वर्तते भूयो दोषैरपि परिवृतः पुरुषसात्विकानां प्रायः पूज्यो भवति भगवत् भक्तिमासाद्य हृद्याम् आक्रान्तावि प्रबलभुजगैः कण्टकैरप्यणाल्पैः किन्नादृत्या सुरभिकुसुमा केतकी भाग्यवाजाम् अयं श्लोकः किं कथयति इत्युक्ते पुनः मनुष्यः बहुभिः दोषैः भगवः दोषाः के भवन्ति नित्य संध्या कर्मानुष्ठानादिकं न कुर्वन्ति यागादिभिः परिवृता सात्विकान् सत्त्वप्रधान मनसां शुद्ध मानसानां जनानां मनोज्ञां भक्तिमासाद्य भगवद्भक्तिमासाद्य कुर्वन्ति नाम पुरुषः पूजो दोषैः बहुविधदोषैः परिवृतः अपि सात्विकानां हृद्यं सत्त्वप्रधानानां हृद्यं मनोज्ञां भगवद्भक्तिमासाद्य भगवान् विष्णुः वर्तते तस्य उपरि भक्तिं उर्वा प्रायः उर्वा पूज्यो भवति एवं केतकी प्रबलाः केचन प्रबलभुजगैः अनल्पैः कण्टकैः नाम भुजगः नाम सर्पः अनल्पबहुभिः कण्टकैः आक्रान्तापि सुगन्धीनि पुष्पाणि यदा वर्तते भाग्यभाजाम् आदरार्हा न भवति भाग्यभाजाम् आदरार्हा न भवति अतः एवं रूपेण गुरुकापुरे विद्यमानाः वर्तन्ते इति दोषः इति पाण्ड्य चोळ देश निवासिते स्मार्त शैवादि वर्णनं क्रियासात्वित वेदेभ्यो ग्राहयत्य श्रुतिर्बहु पाण्ड्य चोळ निवासिभ्यो पंडितेभ्यो नमोस्तुभः पश्यन्तु क्रियासात्वित वेदेभ्यः नाम चोळ पाण्ड्य देशेषु विद्यमानाः स्मार्ताः सर्वदा यज्ञयागादि अनुष्ठानेन सबलीकृताः वेदाः वेदं सबलीकुर्वन्ति वेदाध्ययनं सबलीकुर्वन्ति एवं
ग्राहयद्भ्यः श्रुतिर्बहुत् एवं तावत् ये किं कुर्वन्ति वेदान् ग्राहयद्भ्यः पाठयन्तः पाण्ड्य चोल देशे तु विद्यमानाः तत्र ये स्मार्ताः भवन्ति तेभ्यः सर्वेभ्यः युष्माकं नमः वयं सर्वे तान् नमस्कुर्मः इति नाम अनुष्ठानद्वारा ये तावत् वेदं सफलीकुर्वन्ति ते तावत् पाण्ड्यचोळदेशेषु वसन्ति तेषां पण्डितानां वयं नमस्कारं कुर्मः इति अस्य श्लोकस्य अर्थः। श्लोकार्थः अवगतो वा? अवगतं स्वामी। अत्र वेदान्ति वर्णनम् इतः परं वेदान्ति वर्णनं तार्किक वर्णनम् इत्यादि रूपेण गच्छन्ति। तत्र वेदान्ति वर्णनं बहु अस्ति। अत्र वेदान्ति वर्णनम् इदानीं किञ्चिदिव वदामि। एकक्षरम् कृशाणो सत्यं पुनर्मह्यं पुनः मह्यं किं वरति मह्यम् अमराणामपि ब्राह्मणानामपि येषां न रोचते नमस्क्रिया किं एतेषु मिथ्यावादिना एव बहुलं उपलभ्यते। तत्र अद्वैतिनः मिथ्यावादिनः अमी खलु प्रामाणिकार्थं दूरीकृत्य अप्रामाणिकार्थम् उरुदीकुर्वन्ति नाम ब्रह्मसत्यं जगन्मिथ्या इति ते वदन्ति खलु। एते ब्राह्मणाः चक्षुरादि इन्द्रिय सन्निकर्षद्वारा जायमानः यः विषयः यः अङ्गीकरोति सः प्रामाणिकः। सः तावत् तत् दूरीकृत्य यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्पर्यन्तं विशन्ति इति नायात्मात्मा प्रवचनेन लभ्यः कमेधया नभुगुणस्वेन इत्यत्र स्वकपोलकल्पितमर्थं श्रुतिवाक्यं ये कल्पयन्ति अद्वैतिनः ते एव अत्र वन्ति इति विशदीकरोति। इतः परं प्रत्यक्षगोचरमशेषमपि प्रपञ्चं मिथ्येति मायिनैमे प्रतिपादयन्ति सर्वप्रमाणसरणीम् अतिवर्तमानं ब्रह्माश्रयन्ति न परं भत निर्विशेषं पश्यन्तु। प्रत्यक्षगोचरम् अशेषमपि चक्षुरादि इन्द्रियद्वारा यत् विषयीभूतम् अयं गडः अयं पडा इत्यादि विषयीभूतं तत् सर्वैः आकीटपतङ्गं कृमिकीटादारभ्य देवपर्यन्तं साक्षात् क्रियते चेदपि किं कुर्वन्ति अशेषमपि प्रपञ्चं मिथ्या मायया अविद्या सम्बन्धेन अविद्या तत्र ते मिथ्यां ये वदन्ति ते मायिनः भवन्ति। मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम्। नाम पायिना मायिना इति शब्दस्य कपटिनः इत्यर्थः। ते तावत् इदं प्रपञ्चं नास्त्येव न उत्पन्नं न स्थितम् इति ते वदन्ति। एवं सर्वप्रमाणसरणीमधिवर्तमानं सर्वाणि यानि प्रत्यक्ष अनुमान शब्दादि प्रमाणानि वर्तन्ते तानि सर्वाण्यपि अधिवर्तमानं तदपि अधिक्रम्य विद्यमानं ब्रह्माश्रयन्ति परं वद निर्विशेषं तच्च ब्रह्म निर्विशेषं ब्रह्मैव परमार्थः इति अद्वैतिनः वदन्ति। अद्वैतिनां पक्षः सुस्पष्टतया कविना अत्र निरूपितः वर्तते। पुनः वदामि प्रत्यक्षगोचरमद्वेषमपि प्रपञ्चं मिथ्येति मायिनैमे प्रतिपादयन्ति सर्वप्रमाणसरणीम् अधिवर्तमानं ब्रह्माश्रयन्ति च परं भत निर्विशेषम्। अवगतं वा? पुनः कोपेन सरोषम् अन्त ब्रह्मबन्धयुमे ब्रह्मणे परस्मै दृश्यते। किम् एते परं ब्रह्म आश्रयन्ति ब्रह्मबन्धवः। ब्रह्मबन्धवः इत्युक्ते दुष्टब्राह्मणाः इत्यर्थः। ते तावत्
परत्र विद्यमानं परमात्मानमेव द्रोगतया वदन्ति किम् तद् यदेव सर्वज्ञमपास्तदेकं भवात्तिहारीषु तमाहगमान्ते अज्ञं परं ब्रह्म तदेव भुङ्क्ते संसारतापानिति सङ्गिरन्ते स्वामी ते किं कुर्वन्ति आगमान्ते आगमं नाम वेदान्तः वेदान्ते यदेव ब्रह्म तावत् जाग्रत् स्वप्न सुषुप्त्यादि अवस्थात्रयं रूपेण जानन्ति अंतर्यामित्वेन ये जानन्ति ते तावत् सर्गस्थित्यादिकं वा जानन्ति यः सर्वज्ञः सः सर्वविद् इति श्रुतिवाक्यं वर्तते अतः निर्गतदोषाः जन्मादिविकाराः यस्य वर्तते अज्ञः परं ब्रह्म तदेव भुङ्क्ते संसारतापानिति सङ्गिरन्ते स्वामी संसारस्य तापं किं जन्म जरा मरणम् इति सर्वं भुङ्क्ते अनुभवन्ति कुतः इत्युक्ते द्वासुपर्णा सैजासकाय समानं वृक्षं परिषस्वजाते तयोरण्यं पिम्पलं स्वादुवति अनश्नन्योऽपि चाकशीति इति उक्तमस्ति अतः जीवब्रह्मणोः ऐक्यप्रतिपादकं यत् उक्तं तद्रूपेण वर्तन्ते अतः एते वेदान्तिनः अनादर्तव्याः इति वदति न केवलमपि परस्मै ब्रह्मणे दृश्यन्ते किन्तु तत्प्रमाणेभ्यः श्रुतिभ्यः अपि न केवलं परमात्मानं दृश्यन्ते अपि तु वेदप्रतिपादकश्रुतयः अपि खण्ड्यन्ते किं मिथ्यात्वेकतत्त्वात् श्रुतिषु कुमतिभिः कर्मकाण्डे निरस्त सामान्ये ब्रह्मकाण्डे सह गुणवचनैः शेषितो ब्रह्मशब्दकं मिथ्यात्वास्मिन् विभक्ति प्रकृतिरपि परं ब्रह्मणैवाभिधत्ते वाच्यत्वानाश्च यत्वात् कथमुपनिषदाम् जानतां जानतां ते एतावत् पर्यन्तमस्तु श्वः नास्ति परश्वः धन्योऽस्मि स्वामी।